लक्ष्मीनृसीह करावस्त्रोत्री मोनिकेतन चक्रपाणे योगीश शाश्वत शरण्य भवा लक्ष्मी नृसीह मम दे करावलब ब्रह्मेन्द्र रुद्रमरदर्क किटकोटी संघट्टिताघ्रिकमलाम लक्ष्मीलसत्कुचसरोरुहराजहंसा लक्ष्मीनृसिंह मम देहि करावलम्बं संसारदावदहनाकर भीकरोरु ज्वालावळीभिरतिदग्धतनोरुहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बं संसारजालपतितस्तस्य जगन्निवासा सर्वेन्द्रियार्थबडिशाग्रझषोपमस्य प्रोत्कण्पितप्रचुरतालुकमस्तकस्य लक्ष्मीन्दृसिंह देहि संसारकूमपतिघोरमगाधमूलं सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मीन्दृसिंह देहि करावलम्बम्

व्यग्रस्य रागनि लक्ष्मीनृसिंह मम देहि करावलम्बं संसारसागरनिमज्जनमुह्यमानं दीनं विलोकय विभोकरुणानि धेमां प्रह्लादखेदपरिहारपरावतारा लक्ष्मीनृसिंह मम देहि करावलम्बम् संसारघोरगहने चरतो मुरारे

लक्ष्मीपते यज्ञेश विष्ण यमधुसूदन विश्व केशव जनार्दन वासुदेवा लक्ष्मी सिंह मम करावलंबम एकेन चक्रम चक्रमरेण करेण शंख वामेतरेण वरदा भय पदचिनम लक्ष्मीन्द्रुसिंह मम देहि करावलम्बम् अन्धस्य मे ह्रतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मीन्द्रुसिंह मम देहि करावलम्बं प्रह्लाद नारदपराशरपुण्डरीका व्यासादिभागवत पुङ्गवहृन्निवासा भक्तानुरक्त परिपालन पारिजाता लक्ष्मीनृसीह मम देहि करावलंबम लक्ष्मीनृसीह चरण मधुव्रतेन स्त्र शुभकं भुवि शंकरेण ये तत्पठन्ति मनुजा हरिभक्ति स्यां रूपम